इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचको नवनीत मिश्रः। अग्रे मुख्य वार्ताः। प्रधानमन्त्री नरेन्द्र मोदी ब्रिटेन देशस्य प्रधानमन्त्रिणा सह दृश्य श्रव्य माध्यमेन विभिन्नेषु विषयेषु गभीरा विचारणा कृतवान्। गतदिने देशे 20,000+ अधिकाः कोविड रोगिणः स्वस्थीभूताः जाताः। कोशिकीय आणविक जीव विज्ञान केन्द्र CSIR इत्यनेन संघटनेन कदाचित् कोविड उपचारार्थं प्रथमा औषधि विकसिता। अपि च मई मासे भविष्यमाणा JEE मुख्य परीक्षा स्थगिती कृता। प्रियाः श्रोतारः, कोविड 19 इत्यस्याः संक्रमणे वृद्धि पुनः जायते। एतदर्थं निवेद्यते यत् असावधानतां मा व्यवहरन्तु। 18 वर्षात् अधिक वयोभिः सर्वैः जनैः सूच्यौषधं स्वीकरणीयम्। सममेव उपायत्रय संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु। अथ वार्ताः विशदीकृत्य। प्रधानमन्त्री नरेन्द्र मोदी ब्रिटेन देशस्य प्रधानमन्त्रिणा सह दृश्य श्रव्य माध्यमेन विभिन्नेषु विषयेषु गभीरा विचारणा कृतवान्। अस्मिन् शिखरस्तरीये उपवेशने पारस्परिकान् हितान्, क्षेत्रीयान् वैश्विक विषयान्, द्विपक्षीय सम्बन्धान् च समेत्य सर्वेषु पक्षेषु गहना चर्चा जाता। उपवेशनस्य अनन्तरं यूरोप पश्चिमी विषयाणां संयुक्त सचिवः संदीप चक्रवर्ती वार्ताहरान् प्रतिपादितवान् यत् उपवेशनस्य प्रथमं महत्वपूर्णं निष्कर्षं 30,000+ रूपरेखायाः उद्घोषणा अस्ति। रूपरेखायां 5 महत्वपूर्णानि क्षेत्राणि अभिज्ञातानि। इमानि सन्ति जनानां मध्ये सम्बन्धान् विवर्धनं, व्यापाराः, रक्षा सुरक्षाः, जलवायु परिवर्तनस्य विरुद्धं कार्यवाही करणं, स्वास्थ्यं च। अवधेयास्पदम् अस्ति यत् ब्रिटेन देशस्य यूरोपीय संघात् निष्क्रमणात् द्वयोरपि देशयोर्मध्ये नवीनाः अवसराः समुपलब्धाः सन्ति। अवसराणां पूर्णक्षमतायाः लाभार्थम् एव द्वाभ्यां नेतृभ्याम् अन्तरिम व्यापार अनुबन्धान् अभिलक्ष्य विचारणया सहैव व्यापकं संतुलितं च मुक्त व्यापार सन्धिं FTA एतदर्थं वार्तायाः आरम्भं कर्तुम् उद्घोषणा कृता अस्ति। अनेन सन्धिना पारस्परिक व्यापारं 30,000+ द्विगुणितादपि अधिककरणस्य लक्ष्यम् अस्ति। अस्मिन् उपवेशने द्वौ अपि नेतारौ महामार्याः जातां स्थितिं, चलायमानं संघर्षं च अभिलक्ष्य चर्चा कृतवन्तौ। भारतदेशे कोविड संक्रमणस्य द्वितीयायां घातक्यां लहर्यां ब्रिटेन देशद्वारा तात्कालिक्याः चिकित्सकीय सहायतायाः कृते प्रधानमन्त्रिणा नरेन्द्र मोदिना स्व ब्रिटेन देशीयं समकक्षीयं बोरिस जॉनसन इत्यमुं प्रति धन्यवादम् अपि ज्ञापितम्। गतदिने देशे कोविड संक्रमणस्य 50,000+ अधिकानि नूतनानि प्रकरणानि पुष्टिंगतानि। तत्रैव 20,000+ अधिकाः कोविड रोगिणः स्वस्थीभूताः जाताः। इदानीं देशे कोविड संक्रमणस्य सक्रिय प्रकरणानां प्रतिशतं कुल प्रकरणानां 17% अस्ति। 10 राज्यानि संक्रमणेन सर्वाधिकानि ग्रस्तानि सन्ति। एषु महाराष्ट्र, कर्नाटक, छत्तीसगढ़, दिल्ली, तमिलनाडु, उत्तर प्रदेश, पंजाब, मध्य प्रदेश, गुजरात, केरल राज्यानि सन्ति। विगतासु 24 होरासु कोविड रुज्या 49,44,000+ जनाः मृत्युम् उपगताः। अखिले हि देशे साम्प्रतं यावत् 33,29,00,000+ अधिकानि कोरोना परीक्षणानि सञ्जातानि। भारतीय आयुर्विज्ञान अनुसन्धान परिषदा ICMR इत्यमुना प्रतिपादितं यत् गतदिने 63,16,00,000+ अधिकानि कोरोना परीक्षणानि कृतानि। देशे कोशकीय आणविक जीव विज्ञान केन्द्र CSIR इत्यनेन संघटनेन कदाचित् कोविड उपचारार्थं प्रथमा औषधि विकसिता। अस्याम् औषध्यां प्रतिरोधक क्षमतायाः सर्वे गुणाः सन्निहिताः सन्ति। सर्वकारेण कोविड महामारीं निध्याय मई मासे भविष्यमाणा JEE मुख्य परीक्षा स्थगिती कृता इति वार्ताः।